परमात्मने नमः ॐ वार्ताय प्रतितां भगवतां नारायणेन स्वयं व्यासेन घ्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीं अष्टादशाध्या अम्बत्वामं संददामि नमोस्तुते भवद्वेषी नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दायकपत्र नेत्र ए त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्न पारिजाताय

कं स देवकी देव परमानन्दम् कृष्णं वन्दे जगद्गुरु भीष्मद्रोणतटा जयद्रतजला गान्धार नीलोत्पला शल्यग्राहवसी कृपेण वहनी कर्णेण वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधना दुर्योधनावक्तिनी सोतीर्णा खलु पाण्डवैरणनदी कैवर्तक केशवः पाराशल्यवचः सरोजममनं गीता गन्धोत्कटं नानाक्षानककेसरं हरिकथासम्बोधनाबोधितम् लोके लज्जनशर्पदैरहरः पेपीयमानं मुदा भूयाद्भारतपङ्कजं कलिमलप्रध्वंसिनश्रेयसे मुखं करोति वाचालं फङ्गुं लङ्गयते गिरिं यद्भुपातमहं वन्दे परमानन्दमानम् यं ब्रह्मा वरुणेन्द्र रुद्रमरुदः स्तुन्वन्ति दिव्यै सवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ज्ञानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्द्रं न विदुस्वरासुरगणाः